మునిత్రయ ప్రార్థన. ఏనాక్షరసమామ్నాయం అధిగమ్య మహేశ్వరాత్ కృత్స్నం వ్యాకరణం ప్రోక్తం తస్మై పాణినయే నమః. ఏన ధౌతా గిరః పుంసాం విమలైః శబ్దవారిభిః తమశ్చాజ్ఞానజం భిన్నం తస్మై పాణినయే నమః. వాక్యకారం వదరుచిం భాష్యకారం పతంజలిం పాణినిం సూత్రకారం చ ప్రణతోస్మి మునిత్రయం. ఓం నమః పాణిని కాత్యాయన పతంజలిభ్యః శబ్దవిద్యా సంప్రదాయ ప్రవర్తకేభ్యో మునిభ్యో మహద్భ్యో గురుభ్యః. अस्यां कक्षायां सा अस्य देवता इति अस्य उपाधिकारे यानि सूत्राणि वर्तन्ते तानि एव अनुवर्तयामः. चतुस्त्रिंशत् तमसूत्रं 4 to 34. कालेभ्यो भववत् सा अस्य देवता इति अनुवर्तते. कालेभ्यः भववत्. कालेभ्यः अत्र काल इति शब्दः साक्षात् कालशब्दस्य ग्रहणं न भवति, कालवाचकशब्दानां ग्रहणं भवति. सो कालेभ्यः इत्युक्ते कालविशेषवाचिभ्यः शब्देभ्यः. अत्र भववत् इति उच्यते. भववत् मीन्स् वत् नाम तथा इति अर्थे. भववत् यथा तत्र भवः इति अस्मिन् विषये प्रत्ययाः भवन्ति, ते एव प्रत्ययाः सा अस्य देवता इति अस्मिन् विषयेपि भवन्ति इत्यर्थः. भववत् प्रत्ययाः भवन्ति इत्युक्ते भववत् तत्र भवः इत्यत्र ये प्रत्ययाः भवन्ति तादृशाः एव प्रत्ययाः सा अस्य देवता इति उपाधिकारे अस्मिन् विषये अपि भवन्ति इत्यर्थः. कालविशेषवाचिभ्यः शब्देभ्यः भववत् प्रत्ययाः भवन्ति सा अस्य देवता इति एतस्मिन् विषये. Now we have to take the prakritis of kalavachi shabdas. मासः, अर्धमासः अथवा संवत्सरः, वसंत ऋतु मासाः, प्रावृषि इत्यादयः कालवाचक शब्दाः. मासे भवम् इत्यर्थे मास शब्दात् ठञ् प्रत्ययः. मास प्लस् ठञ् ठस्य इकः मासिक इति भवति. मासिकम् इति रूपं भवति. तत्र भवः इत्यर्थे. तथैव सा अस्य देवता इत्युक्ते मासः देवता अस्य इत्यत्रापि ठक्के तदेव प्रत्ययः ठञ् प्रत्ययो भवति. मासिकम् इति रूपम्. अर्धमास शब्दात्, अर्धमास मीन्स् हाफ् मन्त्, अर्धमासिक ठञ् प्रत्ययः. अर्धमासे भवः इत्यर्थे अर्धमासिकम्. सा अस्य देवता इत्यर्थेपि तदेव प्रत्ययः अर्धमासिकम्. आदिवृद्धिः ठस्य इक आदेशः. संवत्सर शब्दात् संवत्सरे भवः इत्यर्थे संवत्सर प्लस् ठञ्, संवत्सर प्लस् इक आदिवृद्धि सांवत्सर यस्येति च अकारस्य लोपः सांवत्सरिक सांवत्सरिकम् इति रूपं भवति. संवत्सरः अस्य देवता इत्यर्थेपि सांवत्सरिकं रूपं भवति. वसन्तः वसन्तशब्दात्
वसंत मीन्स ऋतुनाम ये मासाः मासद्वयं भवति वसन्तस्य वसंत ऋतौ भवः इत्यर्थे वसंत प्लस ठै वसंत प्लस इक आदि वृद्धि वासन् अत्र अण् भवति अत्र तत्र भवः इति अस्मिन् अधिकारे अण् प्रत्ययो भवति सो वसंत प्लस अण् वासन्तम् इति भवति अनन्तरं प्रावृट् इति शब्दः प्रावृट् मीन्स् वर्षाकालः इत्यर्थः प्रावृषि भवं तन्नाम वर्षाकाले भवम् इत्यर्थे इति विग्रहवाक्ये प्रावृट् इति शब्दात् तस्य प्रातिपदिकं प्रावृष् शब्दात् एण्य प्रत्ययः बै 4-3-17 तत्र भवः इत्यर्थे प्रावृषः एण्यः इति सूत्रात् अत्र एण्य प्रत्ययो भवति तत्र भवः इत्यर्थे सो प्रावृष प्लस एण्य सो दिस बिकम्स प्रावृष्येण्यम् देन तत्र भवः इत्यर्थे एषः प्रत्ययो भवति इति कृत्वा तद् तस्य देवता इत्यर्थेपि स एव प्रत्ययो भवति प्रावृट् अस्य देवता इत्यर्थे प्रावृष्येण्यम् इति रूपं भवति नौ लेट अस गो टू द नेक्स्ट सूत्र महाराज प्रोष्ठपदात् ठै महाराज शब्दात् प्रोष्ठपद शब्दाच्च सा अस्य देवता इत्यर्थे ठै प्रत्ययो भवति महाराजा मीन्स ए ग्रेट किंग प्रोष्ठपद इत्युक्ते नक्षत्रस्य नाम भाद्रपद नक्षत्रं प्रोष्ठपद इति अपरं नाम तस्य इट कंसिस्ट्स ऑफ टू स्टार्स पूर्व भाद्रपद उत्तरा भाद्रपद इट आल्सो डिनोट्स ए मास भाद्रपद मासः महाराज शब्दात् महाराजः अस्य देवता इत्यर्थे ठै प्रत्ययः महाराज शब्दात् ठै तस्य इकादेशः महाराज प्लस इक आदिवृद्धिः महाराजिकम् प्रोष्ठपद शब्दात् प्रोष्ठपद पदः देवता अस्य इत्यर्थे इति विग्रहवाक्ये प्रोष्ठपद शब्दात् ठै प्रोष्ठपद प्लस ठै इक आदेशः आदिवृद्धिः प्रौष्ठपदिकम् इति रूपम् we have got two vartikas in this sutra the vartikam says ठै प्रकरणे तदस्मिन् वर्तते इति नवयज्ञादिभ्यः उपसंख्यानम् in the same prakarana where this ठै विधानम is uktam तदस्मिन् वर्तते सा अस्य देवता इत्यर्थे नास्ति तदस्मिन् वर्तते अस्मिन् तद् वर्तते इत्यर्थे अस्मिन् तद् वर्तते इत्युक्ते इट एग्जिस्ट्स देयर नवयज्ञादिभ्यः उपसंख्यानम् नवयज्ञादिभ्यः अपि ठै प्रत्ययः अस्मिन् वर्तते तदस्मिन् वर्तते इत्यर्थे ठै प्रत्ययः वक्तव्यः इति वार्तिकस्य अर्थः नवयज्ञ व्हाट इज दिस नवयज्ञ शब्द नवयज्ञ आग्रयणं this is an oblation consisting of some fruits at the end of the rainy season offered to deities. It is called navayajna. Navayajna shabdat तदस्मिन् वर्तते नवयज्ञः अस्मिन् वर्तते इति विग्रहवाक्ये नवयज्ञ शब्दात् ठै वक्तव्यः
नवयज्ञो अस्मिन् वर्तते. नवयज्ञ प्लस ठञ् इकादेशः आदिवृद्धिः. नावयज्ञिकः नावयज्ञिकः कालः. अस्मिन् काले नवयज्ञः वर्तते इत्यर्थे. पाकयज्ञ इज अनदर ऑपरेशन. पाकयज्ञः अस्मिन् वर्तते अस्मिन् काले वर्तते इत्यर्थे पाकयज्ञ शब्दात् ठञ् प्रत्ययः इकादेशः पाकयज्ञिकः कालः. The second Vartikam states पूर्णमासाद् अण्. पूर्णमासः अस्यां वर्तते इत्यर्थे पूर्णमास शब्दात् अण् प्रत्ययः वक्तव्यः. सो पूर्णमास प्लस अण् आदिवृद्धि पू पौ भवति पौर्णमास इति भवति रूपम्. This is the name of a tithi, because tithi names are in general, they are in feminine gender. That's why here, because this is annanta shabdah tiddhanai iti sutrena tasmat stri prachayah नीप भवति. पौर्णमासा प्लस ई पौर्णमासी तिथि. Let us go to the next sutra. पितृव्य मातुल मातामह पितामहाः. There is no prachaya mentioned here. The words themselves, that is, the words derived from after joining the prachaya to the prakriti, they are themselves quoted here. So we have to take them as nipatanani. Pitruvya matula matamaha pitamaha iti ete shabdaः nipatyante. अत्र निपातन विषयाः के के इति एकैकं शब्दं स्वीकृत्य वयं वदामः. तन्नाम तत्र समर्थ विभक्तिः का, प्रत्ययः कः, प्रत्ययस्य अर्थः कः, अनुबन्धः कः, सर्वं निपातनादेव ज्ञातव्यं भवति. निपातन विशेषाः उच्यन्ते एकैकं शब्दं स्वीकृत्य. पितृव्य शब्दः पितृमातृभ्यां भ्रातरि अभिधेयौ व्यक्त डुलच् इत्येतौ प्रत्ययौ निपात्येते. पितृशब्दात् तस्य भ्रातरि इत्यर्थे. पितृ मीन्स फादर, भ्रातरि मीन्स ब्रदर, फादर्स ब्रदर इत्यर्थे. अभिधेये मीन्स इत्यर्थे व्यक्त प्रत्ययो भवति. पितृशब्दात् व्यक्त प्रत्ययः his brother इत्यर्थे. सो पितृ प्लस व्यक्त तकारः इत्तु भवति पितृव्यः. पितृव्यः मीन्स फादर्स ब्रदर, एल्डर और यंगर. मातृशब्दात् मातृशब्दादपि भ्रातरि अभिधेये डुलच् प्रत्ययो भवति. मातृ मातुः भ्राता इत्यर्थे मातृशब्दात् डुलच् प्रत्ययः. डुलच् मीन्स उल, उल एव शिष्यते तत्र. अत्र डकारः अनुबन्धः. अनुबन्धात् डकार अनुबन्धात् टेर् लोपो भवति. प्रकृतेः टेर् लोपो भवति. सो मातृशब्दः ऋकारान्तः. तत्र टी ऋकारः, ऋकारस्य लोपो भवति. सो मातृ बिकम्स मात् प्लस उल, मातुल. मातुलः इत्युक्ते मातुः भ्राता, द ब्रदर ऑफ मदर. ताभ्यां पितरि डामहच् प्रत्ययः
मातरि षिच्च ताभ्याम् इत्युक्ते पितृमातृभ्यां पितरि पितुः पिता मातुः पिता इत्यर्थे डामहच् इति प्रत्ययो भवति। आनुषंगिकेन मातृविषये षित् मातरि प्रत्ययः यद् विधीयते तद् षित् भवति। मातरि षिच्च षित्करणस्य प्रयोजनं किं? षित्करणस्य प्रयोजनं ग्नीष् स्त्रीलिंगे ग्नीष् प्रत्ययः। सो टेकिंग वन बाय वन पितुः पिता फादर्स फादर इत्यर्थे पितृशब्दात् द प्रत्यय इज डामहच्। डामहच् मीन्स डकारः इत्तु भवति चकारो इत्तु भवति। डामः आमः इति शिष्यते। Because of ditvam, because of this anubandha, dakara is there. Because of this anubandha, ter lopaha bhavati. So pitru shabde rukarasya lopaha. Pitru becomes pit. Tasmat amaha. So pitamaha iti rupam bhavati. Pitamaha ichukte pituhu pita. Father's father, grandfather. Matuhi pita. मातृ शब्दात् डामहच् प्रत्ययः। अगेन टेर् लोपः ऋकारस्य लोपः मात् भवति। तस्मात् आमः मातामहः। मातामहः इत्युक्ते मदर्स फादर। इंग्लिश इट इज आल्सो कॉल्ड, ही इज आल्सो कॉल्ड ग्रैंडफादर। मातरि षिच्च इत्युक्ते उक्तत्वेन षित्वात् नीष् भवति। नाम पितुः माता मातुः माता इत्यर्थे तद् becomes षित्। That is, we have to add नीष् प्रत्ययः for स्त्रीलिंग। So पितुः माता अत्र पितामह शब्दात् डामहच् प्रत्ययः कृतः। पितामह शब्दात् नीष् पितामही। पितामही इत्युक्ते फादर्स मदर। मातुः माता इत्यर्थे पितुः माता इत्यर्थे पितामही। मातुः माता इत्यर्थे मातृशब्दात् डामहच् नीष् मातामही। There we have got a Vartikam. The Vartikam states, Avehe dugdhe sodha dusa marisachaha vaktavyaha. Avehe dugdham ityarthe. Avi means sheep. Sheep's milk. Dugdha ityukte milk. Sheep's milk ityarthe. Avi shabdat दुग्ध विषये अवेः दुग्धम इत्यत्र दुग्ध इत्यस्य सोढ इति आदेशः, प्रकृतेः आदेशः। सो अवेर् दुग्धम इति विग्रहे दुग्ध इत्यस्य सोढ आदेशः। सोढच् चकारः इत्तु भवति सोढ। अविसोढम भवति। बिकॉज दुग्ध इज नपुंसकम अविसोढम। अत्र अविसोढम इत्यत्र सामान्येन बिकॉज दिस इज आदेश, दुग्ध शब्दस्य आदेशः, आदेश प्रत्यययोः इति सकारस्य सकारः स्यात्, किन्तु निपातनात् तत् कार्यं न भवति, अविसोढम एव भवति। देन अवेर दुग्धम इत्यर्थे एव दुग्ध शब्दस्य दूस इति आदेशः। अविदूसम इति शब्दः।
अविदूषम् अवेर्दुग्धम् इत्यर्थे एव दुग्धशब्दस्य मरीसच् इति आदेशः मरीस अविमरीसम् इति रूपं भवति सर्वमपि अवेर्दुग्धं शीप्स् मिल्क् इत्यर्थे अनदर वार्तिकं we will take up तिलात् निष्फलात् पिञ्ज पेयौ वक्तव्यौ तिलात् तिल शब्दात् तिला means शिशेमं seeds तिल शब्दात् निष्फलात् पिञ्ज पेयौ तिलं निष्फलम् इत्यर्थे निष्फलम् इत्युक्ते सस्यस्थ अवस्थायामेव फलरहितः इत्यर्थः अथवा धान्यावस्थायां प्रयोजनशून्या देयर इज नो कंटेंट ऑफ तिला देयर इट्स ए वेस्टफुल प्रोडक्ट सो पिञ्ज तिल शब्दात् निष्फलम् इत्यर्थे पिञ्ज इति आदेशः तिल निष्फलः तिलः इत्यर्थे तिलपिञ्जः अथवा पेज तिल पेज पेज is also a prachaya tilapejaha another vartikam says a slight change pinjaha chandasi ditcha when pinja adesha is made in veda bhasha that becomes dit means ditva karyani bhavanti ter lopaha ichadi so tila plus pinja इति स्तुते इति स्थिते नाम निष्फलः पिलः इत्येव अर्थः निष्फलः तिलः इत्यर्थे वेदभाषायां तिलपिञ्ज तत्र किं भवति दित्वात् तिलशब्दे अकारः लुप्यते सो इट् बिकम्स् तिल्पिञ्जम् इति रूपं भवति नेक्स्ट तस्य समूहः इति एतदपि समूहाधिकार उपाधिकारं तद्धित प्रकरणे उपाधिकारं तस्य समूहः तस्य इति षष्ठी समूहः इति प्रत्ययस्य अर्थः Atra prachaya is not mentioned here because the prachayas are going to be levied afterwards only. So yadha vihitam prachayaha iti asmabhihi uhitavyam. Nama tasya sutrasya arthaha kaha bhavati tasya iti षष्ठी समर्थात् समूहः इत्येतस्मिन् अर्थे यथा विहितं प्रत्ययो भवति अस्य प्रत्ययस्य योजनाय अर्हाणां प्रतिपादकानां लक्षणम् उच्यते there are certain pradipadikas with a certain lakshana as fit to be added to what this prachaya to be added लक्षणम् एवं भवति तद् लक्षणं प्रकृतिः चित्तवत् भवेत् चित्तवत् मीन्स चित्तं मीन्स माइंड प्रकृति यह शब्दः तद् चित्तवत् भवेत् दैट मीन्स ए प्राणी हैविंग ए माइंड इज टू बी टेकन अथवा आद्युदात्तं भवेत् द शब्द द फर्स्ट वोवेल शुड बी उदात्तम अगोत्र प्रत्ययांतं भवेत् गोत्र प्रत्ययांतं मा भूत् तादृशानां प्रातिपदिकानामेव अत्र उदाहरणं स्वीकरिष्यते अचित्तात् ठक् वक्ष्यति अनन्तरं 4:247 सूत्रे अनुदात्तादेः ऐ वक्ष्यति 4:344 सूत्रे गोत्र प्रत्ययात् शब्दात् वि वक्ष्यति 4:239 केदार शब्दात्
यई वक्षति 4 to 40. So तद्वर्ज्यम, दिस टक् ऐ उयि यई तद्वर्ज्यम अत्र उदाहरणं द्रष्टव्यम्. ते प्रत्ययाः एतस्मिन् प्रकरणे वक्ष्यमाण प्रत्ययान् न बाधन्ते इत्यर्थः. अस्य प्रकरणस्य अधिकारः इनित्र कट्य कट्यचश्च इनित्र कट्यचश्च इति 4 to 51 सूत्रम्. तत्सूत्रपर्यन्तम् अस्य प्रकरणस्य नाम तस्य समूहः इति प्रकरणस्य उपाधिकारप्रकरणस्य तत्र अनुवर्तनं भवति. तत्सूत्रं पर्यन्तं ये प्रत्ययाः विधीयन्ते ते तस्य समूहः इत्येतस्मिन् अर्थे भवन्ति. उदाहरणं स्वीक्रियते. काकानां समूहः. काकशब्दात् अण् प्रत्ययः. काका प्लस अण् काकम्. शुकानां समूहः. काका मीन्स क्रो, शुका मीन्स पैरट. शुकानां समूहः इत्यर्थे शुकशब्दात् अण्. शौकम् इति रूपम्. आदिवृद्धिः शू बिकम्स शौ. बकानां समूहः. बका मीन्स क्रेन, ए पर्टिकुलर बर्ड. बकानां समूहः इत्यर्थे अण् प्रत्ययः. बाकम् इति रूपम्. एते सर्वे अपि समूहवाचकशब्दाः. समूहवाचकपदानि साधारणतया नपुंसकलिङ्गे भवन्ति. There is a Vartikam here in the sutra. Gunadibhyo gramachi vaktavyaha. Gramach is a pratyaya. Gunadibhyaha tat pratyayah vidhiyate. Gunadi. Gunadi ganaha vartate. We will read out that gana. Guna, karana, tattva, shabda, indriya, iti. Etad akriti ganaha. Akriti ganaha means some more words where this same vyakarana karyam occurs, you can take them and include in this gana. So, guna shabdat tasya samuhaha gunanam samuhaha ichyarthe guna shabdat gramachi pratyayah. Gramachi, chakara is added. That is pratyayaswaram chit bhavati. So gramachi, chakaraha it bhavati, gunagramaha. So we should not confuse grama with the word village. Grama is samuhaha ichyarthaha. Gunanam samuhaha gunagramaha. Karananam samuhaha karanagramaha. Karana shabdat gramachi. Karanagramaha. Karana means indriyam. So also the other words. Tattva. Tattvanam samuhaha. Tattvagramaha. Shabdanam samuhaha. Shabdagramaha. Indriya. Indriyanam samuhaha. Indriyagramaha. Ichadaya. Now going to the next sutra. Bhikshadibhyo Anna. भिक्षादिभ्यः भिक्षादिगणः उच्यते. तस्मिन् गणे ये वर्तन्ते शब्दाः तेभ्यः तस्य समूहः इत्यर्थे अण् प्रत्ययो भवति. अत्र विशेषः कः? Why this अण् is taken? In the sutra itself the pratyaya is taken. Earlier under this adhikara yatha vihitam pratyayah bhavati iti vadati sma. So here also yatha vihitameva iti uchyeta. Why this an is added here? Iti pushte sati atra samadhanam an grahanam बाधकानां बाधनार्थम. एषः भिक्षा शब्दः अयं
गुरोश्च हलः इति 303 we have studied this. इति this is भिट् शब्दात् अ इति प्रत्ययः. This is अप्रत्ययान्तत्वात् अन्तोदात्तः भवति. तत्र अनुदात्तादेः ऐ अन्तोदात्तः भवति चेत् अनुदात्त आदि भवति. अनुदात्तादेः ऐ इति 4344 सूत्रे ऐ प्राप्तः भविष्यति. तद् अनः बाधकः भविष्यति. तस्य बाधकस्य बाधनार्थम् अत्र अण् गृह्यते. उदाहरणं भिक्षा शब्दात्. भिक्षा मीन्स् आर्म्स्, ALMS. भिक्षाणां समूहः, तस्मात् भिक्षा शब्दात् अण्. भिक्षा प्लस् अण् यस्य इति च आकारस्य लोपः, आदिवृद्धिः, भि बिकम्स् बै, भैक्षम्. अनन्तरशब्दः भिक्षादिगणे गर्भिणी शब्दः. विल् रैट् औट् दि भिक्षादिगणः. भिक्षा, गर्भिणी, क्षेत्र, करीष, अंगार, चर्मिन्, धर्मिन्, सहस्र, युवति, पदाति, पद्धति, अथर्वन्, दक्षिणा, भूत इति भिक्षादिगणः. सो गर्भिणी शब्दः वर्तते तत्र. गर्भिणीनां समूहः. गर्भिणी मीन्स् प्रेग्नेंट लेडी. प्रेग्नेंट लेडी और प्रेग्नेंट पशु. गर्भिणीनां समूहः. गर्भिणी शब्दात् अण् प्रत्ययः. आदिवृद्धिः गार्भिणम् इति रूपम्. अत्र युवति शब्दः पठ्यते. इन द गण युवति शब्द इज रेड. युवति शब्दात् भस्य अढे तद्धिते इति सूत्रान्तर्गत वार्तिकेन युवति शब्दात् पुंवद्भावः प्राप्नोति. अत्र युवति शब्दः अत्र स्वीकृतः, तत्र अण् प्रयुक्तः इत्युक्त्वा एतद् शब्दस्य ग्रहणसामर्थ्यात् युवति शब्दे भस्य अढे तद्धिते इति सूत्रान्तर्गत वार्तिकेन यद् पुंवद्भावः प्राप्यते तद् न भवति. पुंवद्भावः यदि प्राप्यते युवति शब्दस्य पुंलिङ्गे युवन् शब्दः वर्तते. प्रथमा एकवचने युवा इति. that conversion will not be there, that alteration will not be there. So युवति शब्दः साक्षात् युवति शब्दः एव स्वीकरणीयः. युवतीनां समूहः इत्यर्थे युवति शब्दात् अण् प्रत्ययः. यु गेट्स् आदिवृद्धि यौ, यौवतम् ईकारस्य लोपः यौवतम् भवति. Other words also, kshetra, karisha, similarly an is to be added. Kshetram, karisham, angaram, इत्यादि. सहस्र शब्दात् साहस्रम, सहस्राणां समूहः साहस्रम. पदातीनां समूहः इत्यर्थे पदाति शब्दात् अण्. पादातम्. पादातम् मीन्स् इन्फेंट्री, सेना विभागः. पद्धति शब्दात् पाद्धतम्. दक्षिणा शब्दात् दाक्षिणम्. भूत शब्दात् भौतम् इत्यादयः. नौ गोइंग टू दी नेक्स्ट सूत्र. गोत्रोक्षोष्ट्रोरभ राजन्य राजपुत्र वत्स मनुष्य अजाद वै तस्य समूहः इति अनुवृत्तिः. एताः प्रकृतयः बहवः
वर्तन्ते सन्धिविभागेन तद् परिशीलयामः। गोत्र, उच्छ, उष्ट्र, उरभ, उरभ्र, उरभ्र शब्दः, राज, राजन्य, राजपुत्र, वत्स, मनुष्य, अज, तेभ्यः शब्देभ्यः इत्यर्थः। प्रत्ययः अत्र वै प्रत्ययः। प्रत्ययस्य अर्थः तस्य समूहः इति। गोत्र we know, but we should take only साधारण गोत्र अर्थः, that is अपत्यम् इत्यर्थः, न तु पारिभाषिकं शास्त्रीयं शास्त्रीय अर्थः। शास्त्रीय अर्थः पौत्र प्रभृति गोत्र, पौत्र प्रभृति गोत्रमिति शास्त्रीय गोत्र विषयकः, तद् न स्वीक्रियते, केवलम् अपत्यवाचकमेव स्वीक्रियते, अपत्यमात्रमेव स्वीक्रियते। देन् उच्छ शब्दः, उच्छ मीन्स् ऑक्स, उष्ट्र शब्दः कैमेल, उरभ्र शब्दः, उरभ्र मीन्स् मेषः, राजन् शब्दः किंग, राजन्य, राजन्य मीन्स् क्षत्रिय, राजपुत्रः किंग्स सन, वत्स कॉफ, मनुष्य मैन, अज, अज मीन्स् गोट। तेभ्यः शब्देभ्यः तस्य समूहः इत्यर्थे वै प्रत्ययो भवति। वै मीन्स् अत्र ञकारः इत्तु भवति, तद् केवलम् आदिवृद्ध्यर्थम्। And then vu is to be replaced by aka. Yuvor anakau iti sutrena vu is to be replaced by aka. Now let us take up the words one by one. Aupagavanam samuhaha. Aupagava iti apachyardhaka pratyayah. Upagavasya apachyam an aupagavaha bhavati. So that apachyardhaka aupagava shabdah svikritah. Aupagavanam samuhaha. The group of upagavas sons, ityarthe, sons or daughters. Upagava shabdat, aupagava shabdat, vai pratyayah. Aupagava plus aka. So, aupagavakam iti rupam bhavati. Aupagava shabde anchasya akarasya yasyeti cha iti akarasya lopah bhavati. Tasmat aka. Aupagavakam. Because this is samuhardham, then it is a neutral gender. Kapatavanam samuhaha. Kapatavaha ichapi anprachayanta shabdaha apachyartha shabdaha. Kapatoho apachyam kapatavaha. Kapatavanam samuhaha icharte kapatava shabdat vi. Kapatavakam iti rupam bhavati. Uchchan shabdaha, nakaranta shabdaha, ox. Uchchinam samuhaha icharte uchchan shabdat vi pratyayah. Uchchan plus aka adi vruddhi. Atra nakara lopaha. Atra akarasya akarasyapi lopaha. Nakara lopaha, akara lopaha. So it becomes uchch plus aka. Adi vruddhi. Auchchakam. Ushtra shabdaha. Ushtra akaranta shabdaha camel. Ushtranam samuhaha ityarthe. Ushtra shabdat vi aka. Aushtrakam. Urabhra shabdaha. Urabhra is mesha, sheep or goat. Urabhra shabdat urabhranam samuhaha ityarthe. Urabhra shabdat vi. Aurabhrakam.
आदिवृद्धिः उ बिकम्स औ. राजन् शब्दात् राज्ञां समूहः द ग्रुप ऑफ किंग्स इत्यर्थे राजन् शब्दात् वी प्रत्ययः न स्तद्धितेति टेर् लोपः राजकम् इति रूपं भवति. राजन्य शब्दात् राजन्य मीन्स् क्षत्रिय राजन्यानां समूहः इत्यर्थे राजन्य शब्दात् वी राजन्यकम् इति रूपम्. राजपुत्र शब्दात् राजपुत्राणां समूहः इत्यर्थे राजपुत्र शब्दात् वी राजपुत्रकम्. वत्स शब्दात् वत्सानां समूहः ग्रुप ऑफ कॉव्स वत्स शब्दात् वी आदिवृद्धिः वात्सकम् इति रूपम्. मनुष्य शब्दात् मनुष्याणां समूहः इत्यर्थे मनुष्य शब्दात् वी आदिवृद्धिः अक इति आदेशः मानुष्यकम्. अजानां समूहः ए ग्रुप ऑफ गोट्स और शीप अज शब्दात् वी आजकम् इति रूपम्. अत्र मनुष्य शब्दे कश्चन विशेषः वर्तते. प्रकृत्या अके राजन्य मनुष्य युवानः इति 64162 we are going to get in 6th अध्याय. यलोपो न भवति आपत्यस्य च तद्धिते अनाति इति यकारः उपधायाः लोपः उक्तः तद् न भवति अत्र. देयर इज अ वार्तिकम हियर. वृद्धाच्च इति वक्तव्यम्. The prakrutis mentioned in the sutra, not only those prakrutis, but वृद्ध शब्दादपि वी वक्तव्यः इत्यर्थः. वृद्धानां समूहः इत्यर्थे वृद्ध शब्दात् वी वृद्ध आदिवृद्धिः. सो ऋकार becomes आर् वार्धकम् इति रूपम्. Now going to the next sutra, केदारात् यञ्च. केदारात् यञ्च तस्य समूहः इति वर्तते. केदार शब्दात् यञ् प्रत्ययो भवति च इति उक्तम्. अत्र चकारात् वी अपि भवति. वी इस् अनुवर्तनं फ्रम् दि प्रीवियस् सूत्र. चकारात् तदपि भवति. तस्य समूहः इत्येतस्मिन् विषये. सो वी विल् गेट् टू रूपास्. वन इज यञ् प्रत्ययान्तः, द अदर इज वी प्रत्ययान्तः. दिस इज आफ्टर ऑल अचित्तलक्षणस्य ठक् इति उच्यते. 4-47 प्रथमम् उक्तम्. अचित्तलक्षणस्य ठकः अपवादः. केदाराणां समूहः. केदार मीन्स् क्षेत्रं, सस्य क्षेत्रं. केदाराणां समूहः ए ग्रुप ऑफ सस्य क्षेत्राणि इत्यर्थे केदार शब्दात् यञ् कृते केदार प्लस य आदिवृद्धिः के एकार बिकम्स ऐकार कैदार्यम् इति रूपं भवति. केदार शब्दात् वी आदिवृद्धिः कैदारकम् इति रूपं भवति. कैदार्यं कैदारकम्. एकं वार्तिकम् उच्यते अस्मिन् सूत्रान्तर्गते. गणिकायाश्च यञ् वक्तव्यः. गणिका शब्दात्. गणिका वन ऑफ द मीनिंग्स इज वेश्या, हैर्लेट. गणिकानां समूहः इत्यर्थे गणिका शब्दात् यञ् आदिवृद्धिः गा बिकम्स गा. तस्मात् यञ् प्रत्ययः. गणिका आकारस्य यस्येति च इति लोपः गाणिक्यम् इति रूपं भवति. अत्र केवलं यञ् भवति, वी न भवति. बिकास् इट इज नॉट इन करेन्सी, अनभिधानात्.
Now, going to the next sutra, 41st. ठञ् कवचिनश्च तस्य समूहः इति अनुवर्तते. कवचिनश्च, कवचि शब्दात्, कवचिन् नकारान्त शब्दः, कवचि शब्दात् ठञ् प्रत्ययो भवति तस्य समूहः इत्येतस्मिन् विषये. कवचिनां समूहः. Kavachi means the person wearing a kavacha. That is a protected protection on the body. Who the yodharaha, the persons going to warfare, they wear a kavacha on their body to protect themselves from the onslaught of the weapons. Kavachinam samuhaha icharthe kavachin shabdat vi prachayaha. ठञ् प्रत्ययः. सो तस्य इकादेशः. कवचिन् प्लस इक. अत्र नस्तद्धिते इति अन् इत्यस्य लोपो भवति. कावचिकम् इति रूपम्. कवचिन् शब्दः मत्वर्धीयेन अत्र मत्वर्धीये अत्र प्रत्ययः भवति. इन् प्रत्ययः इप्रत्ययान्तः. प्रत्ययस्वरेण तद् अन्तोदात्तः भवति. तस्मात् अनुदात्तादिलक्षणः ऐ प्राप्ते एतद् अत्र ठञ् इति तस्य अपवादत्वेन ठञ् उक्तम्. अत्र चकारः केदारात् इत्यस्यापि अनुकर्षणार्थः. केदाराणां समूहः इत्यर्थे कैदारिकम. एर्लियर केदार शब्दात् कैदार्यम कैदारकम इति वि प्रत्ययः. अत्र ठञ् अपि भवति. बिकास् ऑफ दिस चकार इन दिस कवचिनश्च इति चकारात् केदार शब्दादपि भवति ठञ्. कैदारिकम इति रूपं भवति. नौ गोइंग टू द नेक्स्ट सूत्र. ब्राह्मण मानव वाडवाद् यन् तस्य समूहः इति अनुवर्तते. ब्राह्मण शब्दः, मानव शब्दः, वाडवा शब्दः. तस्मात् यन् प्रत्ययो भवति. यन् मीन्स् या. बिकास् दिस् इस् अ नित्, नकारः इत्, दिस् विल् नाट् क्रियेट् आदिवृद्धि. ब्राह्मणादिभ्यः शब्देभ्यः यन् प्रत्ययो भवति तस्य समूहः इत्येतस्मिन् विषये. Why this यन् nakara is added? He could have mentioned only ya. This is swararthaha. Only yan in yan ya sishyate. Let us take up some examples. ब्राह्मणानां समूहः इत्यर्थे ब्राह्मण शब्दात् यन्. ब्राह्मण प्लस या यस्येति च अकार लोपः ब्राह्मण्यम. ब्राह्मण्यम मीन्स ब्राह्मणानां, ए ग्रुप ऑफ ब्राह्मण्स. मानवानां समूहः. मानवा मीन्स ए स्मॉल लैड, ए स्मॉल बॉय, ए लिटिल मैन. समटाइम्स इट इज यूज्ड contemptuously also. मानवानां समूहः. मानव शब्दात् यन् प्रत्ययः मानव्यम्. वाडवानां समूहः. That is a group of sheep. वाडवानां समूहः इत्यर्थे वाडवा शब्दात् यन्. वाडव्यम् इति रूपम्. A few vartikams are there in this sutra. वार्तिकम्स् पठामः, वार्तिकानि पठामः. यन् प्रकरणे पृष्ठादुपसंख्यानम्. पृष्ठशब्दादपि तस्य समूहः, तेषां समूहः इत्यर्थे यन् भवति. पृष्ठशब्दात्. पृष्ठा मीन्स् इट हैज गॉट मेनी मीनिंग्स. पृष्ठम वी कैन टेक इट एज ए पेज ऑफ द बुक इज कॉल्ड पृष्ठम. पृष्ठानां समूहः इत्यर्थे पृष्ठ शब्दात् यन्. पृष्ठ्यः. अनदर वार्तिकम् अह्नः खः क्रतौ. क्रतौ इत्यर्थे
Kratu means religious sacrifice. Ahnaha khaha. Ahan shabdat khaprachayah vidhiyate. Ahnam samuhaha icharthe. Ahan shabdat kha. Kha means padakhacha gham iti sutrena ina adeshaha. So ahan shabdat ina shabdat. Ahan plus kha, aha plus ina. Atrapi टेर लोपः भवति नकारान्तत्वात् अह भवति अह प्लस ईन अहीन शब्दः अहीनः मीन्स अहीनः क्रतुः अहनां समूहः इत्यर्थे क्रतौ इति किं क्रतु इति अर्थः न भवति चेत् तत्र एतद् कः न भवति साधारण ऐ एव भवति अहन् शब्दात् ऐ allopo anaha iti because this is bhasanya because I is the prachaya is added akaradi ajadi prachaya so it becomes bhasanya so allopo anaha iti akara lopo bhavati ahnaha adivruddhya a bhavati ahnaha iti rupam bhavati क्रतु भिन्नार्धे खंडिकादिषु दर्शनात् ऐ भवति अत्र अचित्तलक्षणेन 64135 सूत्रेण ठका भवितव्यम् अस्ति खंडिकादिषु दर्शनात् ठकं बाधित्वा अत्र ऐ विधीयते अनदर वार्तिकं परश्वा नस्वक्तव्यः Parshunam samuhaha icharthe. Parshu means the side bones are called parshu. Parshunam samuhaha icharthe. Nasvaktavyaha. Parshvyam. Nas means dakaraha itu bhavati a. Parshvyam. This is Siticha iti 1416 sutrena. Atra asya padatvam पदसंज्ञकं भवति तेन गुणः न भवति और गुणः इति परशु शब्दात् उकारस्य गुणः न भवति और गुणः इति सूत्रं न अन्वयति सो हियर पार्श्वम् इति रूपं भवति अनदर वार्तिकं सेस् वाताद् ऊलः वात शब्दात् वात मीन्स एयर वाताद् ऊलः समूहार्धे वातानां समूहः इत्यर्थे ऊल प्रत्ययः वात प्लस ऊल यस्येति च इति अकारस्य लोपः वात् भवति वातूलः ऊल प्रत्ययः नौ लेट अस गो टू द नेक्स्ट सूत्र ग्राम जन बंधु सहायेभ्यः तल प्रत्ययः तल तस्य समूहः इत्यर्थे ग्रामादिभ्यः ग्राम जन बंधु सहाय शब्देभ्यः तल प्रत्ययो भवति तस्य समूहः इत्यर्थे ग्रामाणां समूहः ग्राम शब्दात् तल ग्रामता भवति दिस इज जनरली तल प्रत्ययान्त शब्दाः स्त्रीलिङ्गे भवन्ति इति कृत्वा अत्र टाप् भवति ग्रामता इति रूपम् ग्रामाणां समूहः ग्रामता जनानां समूहः जनशब्दात् तल टाप जनता बंधूनां समूहः बंधु प्लस ता बंधुता टाप बंधुता सहायानां समूहः बंधु मीन्स रिलेटिव जना मीन्स जनरल ग्राम इज विलेज सहाय इज सहायकः हेल्पर सहायानां समूहः सहायता सहाय प्लस तल तस्मात् टाप सहायता ग्राम शब्दात् अचित्तलक्षणे ठकि प्राप्ते तल विधीयते जन शब्दात् नित् स्वरेण आद्युदात्तत्वेन घयन्तः आद्युदात्ततः अणि प्राप्ते तल विधीयते बंधु शब्दोपि नित् स्वरेण आद्युदात्तः भवति अणि प्राप्ते तल विधीयते सहाय शब्दोपि मध्योदात्तः अणि प्राप्ते तल विधीयते अनदर वार्तिकम आल्सो विल
state here, Gajaccha iti vaktavyam. That means Gajanam samuha ichyarthe api tal pratyaya vaktavyaha. Gaja plus a tal, tasmat top, Gajata, Gajanam samuha, Gajata iti. With this sutra, we will come to our refrain for this class. Om Sahanavavatu Sahanau Bhunaktu Sahaviryam Karavavahai Tejasvinavadhitamastu Ma Vidvishavahai. Om Shanti Shanti Shanti.